योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्ताम् सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो माम् ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। ओम शांति शांति शांति। परम श्रद्धेयाः परम पूज्याः प्रातस्मरणीयाः अस्माकं सर्वेषां समाराधकाः प्रथम ज्योतिर्लिंगाः भगवन्तः श्री सोमनाथचरणाः भगवन्तः पुराण पुरुषोत्तमाः अस्माकं सद्गुरवः पूज्याः गुरवः तथा च शास्त्र प्रणयिनः विद्याव्यासंगिनः श्रवण भक्तिनिष्ठाः संस्कृत भाषानुरागिणः सद्ग्रन्थं सेवमानाः भवन्तः सर्वेऽपि सज्जनाः स्वजनाः। भगवतः पुराण पुरुषोत्तमस्य कृपा प्रसादेन विभोरवात्सल्येन च अद्य पुनरेकवारं भाद्रपद मासे कृष्णपक्षे षष्ठ्यां बुधवासरे एतदनुसारम् अक्टोबर मासस्य चतुर्थे दिनाङ्के त्रयोविंशति उत्तर-द्विसहस्रतमे वर्षे विद्याव्यासंगं कर्तुं शास्त्रचर्चां कर्तुं भगवतः श्रीमच्छङ्कराचार्यस्य वाणीं गातुं श्रोतुं च अवसरः सम्प्राप्तः। इदमस्ति अस्माकं समेषां परमं सौभाग्यम्। अत्रावसरे भवत्सु विराजमानं परमात्मानं नत्वा भवतां समेषाम् एकतन्त्रेण स्वागतम् अभिवादनं च कृत्वा मङ्गलाचरणपूर्वकं वयं विवेकचूडामणिरिति ग्रन्थस्य यात्रां कुर्मः। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। भगवत्पादाः श्रीमच्छङ्कराचार्याः ब्रह्मणः किं स्वरूपं, ब्रह्मणः का सत्ता, ब्रह्मणः किं कार्यम् एतस्मिन् सन्दर्भे मार्गदर्शनं कुर्वन्ति प्रेरयन्ति च। केनापि मृद्भिन्नतया स्वरूपं घटस्य सन्दर्शयितुं न शक्यते अतो घटः कल्पित एव मोहान् मृदेव सत्यं परमार्थभूतम्। मृदा विनिर्मितः एकः घटः अस्ति। एतस्मिन् घटे यदि किमपि सत्यमस्ति चेदस्ति मृत्तिका। मृदा विनिर्मितः अयं घटः कुम्भः अस्ति। तर्हि घटः इति अस्माभिः एका संज्ञा प्रदत्ता, किन्तु मृत्तिकया एव तस्य घटस्य तस्य कुम्भस्य रचना जाता वर्तते इति कृत्वा अन्ततो गत्वा मूलतः तत्र मृत्तिका एव अस्ति। मृत्तिकायाः पात्रमिति अस्माभिः वक्तव्यं भवति। वयं कुम्भः अस्ति इति वदामः। तद्वत् एतस्य जगतः अस्तित्वं येन कारणेन अस्ति तद् ब्रह्मतत्त्वम् अस्ति। तेन ब्रह्मणा एव इदं जगत् अस्ति। कारणं परमं चरमं अन्तिमं सत्यं तदेव अस्ति। यथा घटः अस्ति, दीपः अस्ति, विविधानि मृदा विनिर्मितानि पात्राणि सन्ति, किन्तु तत्र पात्रं संज्ञया भिन्नम् अस्ति, किन्तु वास्तविक रूपेण तत्र मृत्तिका एव अस्ति।
तद्वत् सम्पूर्णस्य एतस्य जगतः निर्माता रचनाकारः कश्चिदेकः अस्ति। तत्तत्त्वं ब्रह्मतत्त्वम् अस्ति। अध्यात्म परंपरायां दार्शनिक परंपरायां ब्रह्म इति शब्देन तदस्माभिः अवगम्यते। ब्रह्मेति परमात्मेति भगवान् इति शब्दते। तर्हि इदं ब्रह्मतत्त्वम् अस्ति, अयं भगवान् अस्ति, अयं परमात्मा अस्ति। संस्कृत भाषायां विविधानि रूपाणि पदानि नामानि च सन्ति। यदि वयं श्री विष्णोर् दिव्य सहस्रनाम स्तोत्रस्य पाठं कुर्मः, श्री पुरुषोत्तम सहस्रस्य पाठं कुर्मः चेत् तत्र भगवतः विविधानि नामानि सन्ति। तद्वत् जगति विद्यमानाः सर्वेपि पदार्थाः नाम्ना भिन्नाः सन्ति। परमार्थरूपेण इदम् एकमेव तत्त्वं वर्तते, यस्य एकस्य तत्त्वस्य वयम् उपासनां कुर्मः, वयं समुपासकाः। तद्वत् अत्रापि घटस्य कुम्भस्य उदाहरणं दत्त्वा भगवत्पादाः कथयन्ति, यथा मृदा विनिर्मितानि विविधानि पात्राणि सन्ति, किन्तु तत्र परमं सत्यं चरणं सत्यम् अस्ति एकं मृत्तिका एव। तद्वत् ब्रह्मणापि इदं जगत् निर्मितं, किन्तु एतस्य जगतः अन्तिमं परमं चरमं सत्यम् अस्ति ब्रह्मतत्त्वम्। अस्माभिः नाम्ना एव व्यवहारः क्रियते। यद् एतस्य पदार्थस्य एतस्य वस्तुनः इदं नाम अस्ति, तेन नाम्ना वयं व्यवहारं कुर्मः, किन्तु तत् अन्तिमं सत्यं नास्ति। अयमपि ब्रह्मणः अंशः अस्ति, अयमपि ब्रह्मणः अंशः अस्ति इति अस्माभिः वक्तव्यं भवति। वयं तन्न वदामः। अतः अस्माभिः अनेन प्रकारेण अनेन नाम्ना एव एतत् स्वीकर्तव्यं भवति। सद्ब्रह्म कार्यं सकलं सदेवं तन्मात्रमेतन्न ततोऽन्यदस्ति अस्तीति यो वक्ति न तस्य मोहो विनिर्गतो निद्रितवत् प्रजल्पः। सद्ब्रह्म कार्यं सकलं सत् एवं तन्मात्रम् एतत् न ततः अन्यत् अस्ति अस्ति इति यः वक्ति तस्य मोहः विनिर्गतः निद्रितवत् प्रजल्पः इति पदच्छेदः। भगवत्पादानां वाणी काचिद् विलक्षणा वर्तते, विशिष्टा वर्तते। भवतु अत्र दार्शनिक सिद्धान्ताः एव सन्ति, किन्तु तस्य दर्शनस्य प्रतिपादनं भगवत्पादैः बहु विशिष्टतया विविधतया च क्रियते। श्लोकेषु प्रायः मूलशब्दाः एव अस्माभिः स्वीकर्तव्याः भवन्ति। संस्कृतशब्दानां पूर्णः बोधः अस्ति चेत् तत्र ज्ञाने विप्रतिपत्तिः न भवति, कष्टं नानुभूयते। तर्हि किं कथयति अयं श्लोकः? तस्य श्लोकस्य किं कथनमिति अस्माभिः ज्ञेयं भवति। अत्रावसरे श्लोकेऽस्मिन् एतत् जगत् ब्रह्मणः कार्यम् अस्ति। कारणं किम् अस्ति इति स एव जानाति। कारणं कर्तुम् अकर्तुम् अन्यथा कर्तुं समर्थः स एव ईश्वरः अस्ति। तर्हि यदा किमपि कर्तुम् इच्छति चेद् करोति इति कर्तुं न इच्छति चेद् अकर्तुं प्रकृतेः ब्रह्मणः ये नियमाः सन्ति तेषां नियमानाम् उल्लङ्घनं कृत्वापि यदि तेन किमपि कर्तव्यमस्ति चेत् तथापि सः किमपि करोति। एवं च अत्रापि सः कथयति, कः कथयति? तर्हि ब्रह्मतत्त्वमिदं कथयति। अत्र भगवत्पादाः श्रीमच्छङ्कराचार्याः अत्र वर्णयन्ति। किं वर्णयन्ति? सद्ब्रह्म कार्यम्। कार्यकारणयोः कश्चिदेकः सम्बन्धः भवति। कार्यकारणयोः एकः सम्बन्धः भवति। जगत् अस्माभिः इदानीम् एतदेकमेव स्मर्तव्यमस्ति। किं स्मर्तव्यमस्ति? तर्हि एकमेव कार्यमस्ति। ब्रह्मणः कार्यं किं? जगन्निर्माणम्।
जगत् निर्माति, ब्रह्मणा इदं जगत् निर्मितम्, एतस्य जगतः स एव पालकः अस्ति, स एव पोषकः अस्ति, स एव सृजति, स एव रक्षति, स एव संहरति। बहवः श्लोकाः श्रीमद्भागवत महापुराणे तादृशाः सन्ति येषां श्लोकानां वर्तमानकाले उपस्थितिः भवति, किन्तु स एव सृजति, स एव पाति, स एव संहरति, एवं प्रकारेण अस्ति। तद्वत् अथर्वशीर्षेषु अपि अस्माभिः श्रूयते त्वं कर्ता, त्वं धर्ता, त्वं संहर्ता, एवं प्रकारेण। तर्हि जगत् करोति, जगत् पालयति, जगत् संहरति, तदेकमेव तत्त्वमस्ति, किन्तु कार्यत्रयमस्ति इति कृत्वा विभागः कृतः। यत् सर्जनम् अनेन क्रियते इति कृत्वा ब्रह्मा सर्जकः अस्ति, विष्णुः पालकः अस्ति, भगवान् शङ्करः संहारकः अस्ति, किन्तु कर्मणा तत्र भेदः अस्ति। सर्जनात्मकं कर्म ब्रह्मणः अस्ति इति कृत्वा ब्रह्मा एतस्याः सृष्टेः सर्जनकर्ता, भगवान् नारायणः सृष्टेः पालनं करिष्यति इति कृत्वा भगवान् नारायणः पालकः, भगवान् शङ्करः जगतः संहारं विधास्यति इति कृत्वा अयं संहारकः। तत्र आगच्छति कादम्बर्यां बाणभट्टः कविः कथयति, मङ्गलाचरणेव रजोजुषे जन्मनि सत्त्ववृत्तये स्थितौ प्रजानां तत्र पालनकर्ता, पोषणकर्ता, संहारकर्ता कश्चित् भिन्नः अस्ति। रजोजुषे जन्मनि सत्त्ववृत्तये स्थितौ प्रजानां, तत्र उक्तं वर्तते अजाय सर्गस्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मने नमः। तर्हि तत्र त्रयः गुणाः दर्शिताः सन्ति। सर्जकस्य वा सर्जनस्य एकः गुणः, पालनस्य एकः गुणः, संहारस्य एकः गुणः, एवं प्रकारेण तत्र प्रोक्तमस्ति। किन्तु अत्र उक्तं सद्ब्रह्म कार्यं, ब्रह्मणः इदं कार्यमस्ति। जगत्, कश्चित् पृच्छति इदं जगत् किम् अस्ति, तर्हि अस्माकम् उत्तरम् एकमेव भवतु। तदुत्तरं किमस्ति? जगत् ब्रह्मणः कार्यम् अस्ति, जगत् ब्रह्मणः कार्यम् अस्ति। सकलं सदैवं, सदा सकलम् इदं ब्रह्मणः कार्यम्। तर्हि इदं ब्रह्मणः कार्यम्, जगत् अर्थात् ब्रह्मणः कार्यम्। किं कारणं? स एव जानाति। एकाकी रमते बुधः, एतादृशमपि वाक्यं प्रसिद्धम् अस्ति। एकोऽहं बहुस्यां प्रजायै, एतदपि प्रसिद्धं वाक्यम् अस्ति। किन्तु यदा सः चिकीर्षति, चिकीर्षति नाम कर्तुम् इच्छति। किं कर्तुम् इच्छति? इदानीम् अहम् एकः एव अस्मि, अतः एकेन क्रीडा न भवति, एकेन लीला न भवति इति कृत्वा बहुत्वं प्रापयितुं तद् ब्रह्मतत्त्वम् एकम् एव विविधानि रूपाणि धृत्वा जगत् सृजति, पश्चात् स एव तत्र क्रीडति। तर्हि एकोऽहं बहुस्यां प्रजाये, वैविध्यं द्रष्टुं ज्ञातुं पुनः विविधानि रूपाणि धृत्वा सः आगच्छति। तर्हि अत्रापि उक्तं वर्तते यदिदं जगत् ब्रह्मणः एकं कार्यं वर्तते, ब्रह्मणः एव अत्र सत्ता अस्ति, ब्रह्मतत्त्वमेव सर्वोपरि अस्ति, ब्रह्मतत्त्वं विहाय अन्यत् किमपि नास्ति, अन्यत् किमपि अस्ति इति कश्चित् वदति चेत् भ्रान्तिः अस्ति, भ्रमः अस्ति, विवर्तः अस्ति, वादः अस्ति, विविधानि नामानि सन्ति, भ्रान्तिः अस्ति। ब्रह्मतत्त्वं विहाय एकमपि तत्त्वं नास्ति, कश्चित् वदति ब्रह्मतत्त्वं विहाय इदमपि तत्त्वम् अस्ति चेत् सा भ्रान्तिः। तर्हि यथा कश्चित् जनः निद्रायां भवति, एवं च केचन जनाः तादृशाः भवन्ति ये निद्रायां प्रलपन्ति, निद्रायां वदन्ति। तर्हि निद्रायां पूर्णबोधः नास्ति, अज्ञानवशात् सः जल्पति, वदति,
तद्वत् जागृतावस्थायामपि यदि कश्चित् कथयति ब्रह्मतत्त्वं विहाय इदमपि तत्त्वम् अस्ति, इदमपि अस्ति, एतस्यापि सत्ता अस्ति, एतस्यापि अस्तित्वम् अस्ति चेत् सः निद्रायां यथा कश्चित् जल्पति तद्वत् स अयमपि जल्पति इति उक्तमत्र। विनिर्गतो निद्रितवत् प्रजल्पः। अत्र निद्राकारणेन निद्रावस्थायाम् अनेन इदम् उच्यते इति अत्र उक्तं वर्तते भगवत्पादैः। एकमेव कारणं सत् कारणम् अस्ति। कारणं किं? सत्। कार्यं किं? जगत् इति अस्माभिः स्मर्तव्यम्। सत्, चित्, आनन्दः इति त्रयः शब्दाः सन्ति। तत्र एकः शब्दः, प्रथमः शब्दः अस्ति सत्। सत्कारणात् सांख्यकारिका इति कश्चित् एकः ग्रन्थः, तस्मिन् ग्रन्थे सत्कार्यवादः अस्ति। सत्कार्यवादः। तर्हि अत्रापि अस्माभिः इदानीम् एतद्वयं स्मर्तव्यम्। एतावत् पर्यन्तम् अस्माभिः एकं ज्ञातम्, इदानीं द्वितीयं तत्त्वम्। एकं ज्ञातं नाम किं ज्ञातम्? एतस्य जगतः कारणं किम्? तर्हि एतस्य जगतः कारणम् अस्ति सत्। तर्हि एतस्य जगतः निर्माता इदं जगत् कार्यमस्ति। तर्हि कस्य कार्यमस्ति? ब्रह्मणः कार्यमस्ति। इदं जगत् ब्रह्मणः कार्यम्। एवं च सत्कारणम्। एतस्मात् कारणात् समुत्पन्नं कार्यम्। कार्यकारणसम्बन्धः कश्चित् भवति। कार्यं विना कारणं न भवति, कारणं विना कार्यं न भवति। तर्हि ब्रह्मणः इदं कार्यम्। ब्रह्मणः कार्यं किं? कार्यशब्दस्य कः अर्थः भवति? कार्यं कर्तुं योग्यं कार्यं। कर्तुं योग्यं कार्यं। यथा भोक्तुं योग्यं भक्ष्यं, पातुं योग्यं पेयं, गातुं योग्यं गेयं। तद्वत् अत्र उक्तं वर्तते। पातुं योग्यं पेयं तदस्ति। तद्वदत्र उक्तमस्ति कर्तुं योग्यं कार्यं। परमात्मा विचारयति, ब्रह्मतत्त्वं विचारयति। यदि कर्तुं योग्यं किमपि अस्ति तत् कार्यमस्ति। तत् कार्यं किमस्ति? तर्हि तत् कार्यमस्ति जगत्। जगतः निर्माणं किमर्थं कृतं? कश्चित् पृच्छति, कश्चित् जीवात्मा पृच्छति किमर्थम् इदं कार्यं? तर्हि परमात्मा कथयति कर्तुं योग्यम् अस्ति इति कृत्वा कार्यम् अस्ति। कार्यशब्दस्य कदापि अस्माभिः व्युत्पत्तिः न दृष्टा, कश्चित् अर्थः बोधः न ज्ञातः इति कृत्वा तत्र क्रियापदमस्ति वा कृदन्तपदमस्ति इति धिया एव अस्माभिः कार्यशब्दस्य श्रवणं विहितं। कार्यं त्वया एतत् कार्यं, त्वया एतत् न कार्यम् इति अस्माभिः उच्यते। तत्र कृ धातुः अस्ति, किन्तु विध्यर्थ कृदन्त पदमस्ति इति न। इदमपि एकं स्मर्तव्यं। कार्यम् इति कश्चित् वदति, तत् कार्यम् इति कः प्रयोगः? कृदन्त प्रयोगः। किं कृदन्त पदं तत्र? किं कृदन्तम्? तर्हि तत्र अस्माभिः वक्तव्यं भवति यत् विध्यर्थ कृदन्तम् अस्ति। त्वया गन्तव्यं, त्वया पातव्यं, त्वया श्रोतव्यं, त्वया वक्तव्यं, त्वया कार्यम्। एतानि सर्वाण्यपि उदाहरणानि सन्ति विध्यर्थ कृदन्तस्य। अतः ब्रह्मणः इदं कार्यं। किं कार्यं? कर्तुं योग्यं कार्यं। किं कारणं? सत् कारणम्। अतः सत्कार्यवादः इति अत्र स्पष्टः भवति। अतः भगवत्पादानां सांख्यकारिका ग्रन्थे, विवेकचूडामणि ग्रन्थे सांख्यकारिकायाः अपि सिद्धान्ताः सन्ति। अयम् एकः तादृशः ग्रन्थः यस्मिन् ग्रन्थे प्रायः दर्शनानामपि सिद्धान्ताः आगच्छन्ति। अतः अन्यत् किमपि प्रयोजनं, कारणं नास्ति। अन्यत् किमपि कारणं नास्ति। यथा अस्माभिः पूर्वं ज्ञातम्, एकः कुम्भः अस्ति, यस्मिन् कुम्भे गङ्गाजलेन सः कुम्भः पूरितः अस्ति, पूर्णः अस्ति। एकः कुम्भः तादृशः अस्ति यत्र सामान्य जलम् अस्ति, गृहे यत् जलं वर्तते तत् जलं तत्र पूरितम् अस्ति। तर्हि अस्माभिः उच्यते इदं सामान्य जलम् अस्ति, इदं गङ्गाजलम् अस्ति। अयं गङ्गाजलेन पूरितः घटः अस्ति, अयं सामान्य जलेन पूरितः कुम्भः अस्ति, घटः अस्ति। किन्तु तत्र जलयोः भेदः अस्ति।
किन्तु कुम्भत्वं समानं वर्तते, जले भेदः वर्तते। आचार्यचरणानां श्रीमद्वल्लभाचार्याणां कश्चिदेकः 16 ग्रन्थेषु एकः ग्रन्थः अस्ति जलभेदः। तत्र विविधानि जलानि विविधस्य जलस्य तत्र उदाहरणं दत्त्वा भगवत्पादैः श्रीमद्वल्लभाचार्यैः जीवस्यापि विविधाः भेदाः विविधाः प्रकृतयः सन्ति इति तत्र जलभेदप्रकरणे उक्तं वर्तते। तत्र न गच्छामः। अत्रापि अस्माभिः उच्यते अयमपि कुम्भः अस्ति, अयमपि कुम्भः अस्ति, तर्हि एतयोः द्वयोः कुम्भयोः कः भेदः? कश्चित् पृच्छति चेदस्माभिः किम् उच्यते? दुग्धेन भरितः अयं कुम्भः, जलेन पूर्णः अयं कुम्भः, गंगाजलेन पूर्णः अयं कुम्भः। तर्हि सर्वत्र कुत्रचित् जलमस्ति, कुत्रचित् गंगाजलमस्ति, कुत्रचित् क्षीरमस्ति, दुग्धमस्ति, किन्तु घटत्वं सर्वत्र अस्ति। तद्वत् जगति अपि विविधाः पदार्थाः सन्ति, किन्तु तेषु सर्वेषु पदार्थेषु संज्ञया तत्र वैविध्यम् अस्ति। नामदृष्ट्या सर्वत्र भेदाः सन्ति, किन्तु तात्विकदृष्ट्या उच्यते चेत् सर्वत्र ब्रह्मतत्त्वम् अस्त्येव इति अत्र कथनस्य बीजं तात्पर्यमस्ति इति घटस्य कुम्भस्य उदाहरणं दत्त्वा भगवत्पादाः इदमेव सिद्धं कुर्वन्ति यत् यथा घटत्वं सर्वत्र अस्ति तद्वत् ब्रह्मत्वं सर्वत्र अस्ति इति कथनस्य बीजं। तद्वत् अत्र उक्तं वर्तते स्वरूपतः, रूपदृष्ट्या कदाचित् भेदः अस्ति, स्वरूपतः समानता वर्तते। स्वरूपतः घटस्यैव उदाहरणं दत्त्वा इदमत्र स्पष्टं कृतमस्ति। अस्तीति यो वक्ति न तस्य मोहो विनिर्गतो निद्रितवत् प्रजल्पः। तर्हि घटस्य उदाहरणं दत्त्वा विविधाः कुम्भाः सन्ति, कुम्भेषु विविधाः पदार्थाः सन्ति, किन्तु यदि स्वरूपदृष्ट्या अवलोक्यते भवतु सुवर्णस्य कुम्भः अस्ति वा रजतस्य कुम्भः अस्ति वा मृत्तिकाया कुम्भः अस्ति, किन्तु एकः शब्दः समानरूपेण सर्वत्र अस्ति यत् कुम्भः अस्ति। जलस्य कुम्भः अस्ति वा गंगाजलस्य कुम्भः अस्ति, किन्तु कुम्भत्वं समानं सामान्यदृष्ट्या सामान्यतया अयम् एकः शब्दः सर्वत्र प्रयुक्तः अस्ति इति अस्माभिः न विस्मर्तव्यम्। तद्वत् ब्रह्मतत्त्वं सर्वत्र जगति विद्यमानं वर्तते। उपस्थितम् इदम् एकं तत्त्वम् अस्ति, यस्य कस्यापि पदार्थस्य अस्माभिः उल्लेखः क्रियते नाम्ना तत्र भेदः अस्ति। तात्विकदृष्ट्या स्वरूपदृष्ट्या तदेकं रूपं समानम् अस्ति। तर्हि एवं प्रकारेणैव एतस्मिन् जगति कश्चित् महापुरुषः भवति, कश्चित् पापी पुरुषः भवति, कश्चित् उत्तमः जनः भवति, कश्चित् अधमः जनः भवति। अस्माभिः उच्यते गुणदृष्ट्या अयम् उत्तमः, दोषदृष्ट्या अयम् अधमः, किन्तु तात्विकदृष्ट्या स्वरूपदृष्ट्या उच्यते चेत् उत्तमजने अपि ब्रह्मतत्त्वम् अस्ति, अधमजने अपि ब्रह्मतत्त्वम् अस्ति इति अस्माभिः न विस्मर्तव्यम्। किन्तु अस्माभिः गुणदृष्ट्या एव एते सर्वेपि भेदाः दर्शिताः सन्ति। भेददृष्टिः कुतः समागता? भेददृष्टिः समागता गुणदृष्ट्या एव। विविधानां पदार्थानां विविधानां वस्तूनां विविधाः गुणाः सन्ति इति कृत्वा तत्र संज्ञा भिन्ना भिन्ना वर्तते। यथा एकम् आभूषणं तादृशमस्ति यद् आभूषणम् अस्माभिः कर्णे एव धर्तुं शक्यते, एकम् आभूषणं तादृशमस्ति यद् आभूषणम् अस्माभिः कण्ठे एव धर्तुं शक्यते। तर्हि एकम् आभूषणं तादृशमस्ति यद् आभूषणम् अस्माभिः पादयोः धर्तुं शक्यते, एकम् आभूषणं तादृशमस्ति यद् अस्माभिः हस्ते धर्तुं शक्यते। तर्हि आभूषणे स्थितं सुवर्णं तु समानमेव अस्ति, किन्तु गुणदृष्ट्या तेषां सर्वेषां भेदः वर्तते। कर्णे यद् आभूषणं धृतं तस्य गुणः भिन्नः अस्ति, कंठे यद् आभूषणं धृतं तस्य गुणः भिन्नः अस्ति। अतः गुणदृष्ट्या अस्माभिः भेदाः कृताः सन्ति, नान्यथा एतेषु सर्वेषु आभूषणेषु इदमेकं तत्त्वं समानमस्ति, यत् तत्त्वमस्ति सुवर्णतत्त्वम्।
यथा बहवः कुंभाः सन्ति किन्तु तेषु सर्वेषु कुंभेषु एकं तत्त्वं समानमस्ति मृत्तिका। तद्वत् विविधानि आभूषणानि सन्ति किन्तु तेषु सर्वेषु आभूषणेषु एकं सुवर्णं समानं तत्त्वमस्ति। तद्वद् विविधाः जनाः सन्ति, विविधाः पदार्थाः सन्ति, विविधानि वस्तूनि सन्ति किन्तु एतस्य सम्पूर्णस्य जगतः निर्माता कश्चित् एकः एव अस्ति इति कृत्वा ब्रह्मतत्त्वं सर्वेषु समानतया एव विभक्तम् अस्ति, व्याप्तम् अस्ति इति अस्माभिः न विस्मर्तव्यम्। अतः अयम् उत्तमः जनः, अयम् अधमः जनः इति अस्माभिः या संज्ञा दीयते तद् गुणाधारेण दीयते, गुणाधारेण सा संज्ञा अस्माभिः प्रदीयते। किन्तु तत् सत्यस्वरूपं, वास्तविकस्वरूपं, स्वस्वरूपं, तात्विकं स्वरूपं तु एकमेव सर्वेषां समानं वर्तते, तदस्ति ब्रह्मस्वरूपम्। अतः अहं ब्रह्मास्मि इति महावाक्यम् आगतम्। यजुर्वेदस्य इदं महावाक्यमस्ति किन्तु तदानीम् आगतं यद् इदं तत्त्वम्, इदं ब्रह्मतत्त्वं सर्वेषु समानरूपेण वर्तते इति कृत्वा अहं ब्रह्मास्मि इति वचनं सर्वेपि वक्तुं प्रभवन्ति, सर्वेपि वक्तुं जानन्ति, सर्वेपि वक्ष्यन्ति, सर्वेषाम् अधिकारः वर्तते एतस्मिन् वाक्ये। कश्चित् तथा न कथयति यदहं प्रतिदिनं प्रातः विवेकचूडामणिं शृणोमि इति कृत्वा अहं ब्रह्मास्मि इति वचनं मह्यमेव अस्ति, तुभ्यं नास्ति इति वक्तुं न शक्यते। यः विवेकचूडामणिं शृणोति, यः विवेकचूडामणिं पठति, यः विवेकचूडामणिं श्रावयति, ते सर्वेपि अधिकारिणः सन्ति। कदाचित् ये विवेकचूडामणि इति शब्दः अपि येन न श्रुतः, कोऽयं विवेकचूडामणि ग्रन्थः, कः अस्य ग्रन्थस्य रचयिता, किमपि एतस्मिन् विषये न जानाति, सोऽपि जनः वक्तुं शक्नोति यदहं ब्रह्मास्मि। कारणं ब्रह्मतत्त्वं समानरूपेण सर्वत्र व्याप्तम् अस्ति, कस्यचित् एकस्यैव तत्र अधिकारः अस्ति इति न। भवतु वस्तूनि सन्ति, वस्तूनि वक्तुं न जानन्ति इति कृत्वा वस्तूनि कदाचित् न वक्ष्यन्ति यद् अहं ब्रह्मा अस्मि इति, किन्तु तत्रापि ब्रह्मतत्त्वम् अस्ति। अतः भगवत्पादैः उक्तमस्ति ब्रह्म सत्यं जगन्मिथ्या जीवो ब्रह्मैव नापरः। यदा एतस्य एकस्य ब्रह्मतत्त्वस्य साक्षात्कारः भवति तदानीं ज्ञातुं शक्यते यत् इतः परम् एतस्य जगतः इदमेव, इदं तत्त्वं व्याप्तं सर्वत्र समानरूपेण वर्तते, यत् तत्त्वं ब्रह्मतत्त्वरूपेणैव अस्ति, विभक्तम् अस्ति, व्याप्तम् अस्ति। जगन्मिथ्या इति उक्तं, नान्यथा विचारः आगच्छति कदाचित् कदाचित्। अहं तस्मिन् विषये तथा विचारयामि, यदि भगवता एव इदं जगत् निर्मितं तर्हि भगवतः निर्मितं जगत् मिथ्या कथं भवितुमर्हति? तर्हि ब्रह्म सत्यम् इति कथनेन तात्पर्यं किम् अस्ति? जगत् मिथ्या इति कथनेन तात्पर्यं किम् अस्ति इति प्रश्नः भवति। ब्रह्मतत्त्वं यदि सत्यम् अस्ति, ब्रह्मतत्त्वं यदि सर्वकालीनम् अस्ति, तर्हि तस्य कार्यस्यापि सर्वकालीनता एव भवति। किन्तु परमात्मा कदाचित् कदाचित् जगत् निर्माति, पालयति, किन्तु संहरति, पुनः सम्पूर्णं जगत् स्वस्मिन् स्थापयति। यदा स्वस्मिन् स्थापयति तस्मिन् समये तु ब्रह्मतत्त्वं भवति, जगत् न भवति। अतः ब्रह्म सत्यम्, अतः जगत् मिथ्या। नान्यथा येन जगदीशेन इदं जगत् निर्मितं तेन जगदीशेन निर्मितं तत्त्वं शाश्वत तत्त्वमेव भवति, सनातन तत्त्वमेव भवति। यथा जगदीशस्य सत्ता सदा सर्वदा अस्ति, तद्वत् तस्य जगदीशस्य यत् कार्यम् अस्ति तस्य कार्यस्यापि सत्ता सदा सर्वदा भवति, किन्तु तथा नास्ति। ब्रह्मतत्त्वं वा ब्रह्म सत्यं जगन्मिथ्या जीवो ब्रह्मैव नापरः। तत्र पूज्यचरणाः जगद्गुरवः श्री कृपालुजी महाराजाः कथयन्ति यद् आयुः परमात्मनः अस्ति तदेव आयुः जीवात्मनः अपि वर्तते। अयं जीवः पुरातनः नास्ति, अयं जीवः अपि सनातनः अस्ति। यदा ब्रह्मणः आविर्भावः जातः, यदा भगवतः आविर्भावः जातः, तत्सममेव, तेन सममेव, तेन साकमेव एतस्य जीवात्मनः अपि आविर्भावः जातः। किन्तु एतस्य शरीरस्य नाशः भवति। परमात्मनः
नाशः न भवति इति कृत्वा इदं यद् अंशभूतं तत्त्वमस्ति तत् तत्र विलीनं भवति। अतः जीवो ब्रह्मैव नापरः इति उक्तम्। अतः ब्रह्म सत्यं जगत् मिथ्या। इदं वचनं बहु महत्त्वपूर्णमस्ति। श्लोकार्धेन प्रवक्ष्यामि यदुक्तं ग्रन्थकोटिभिः ब्रह्म सत्यं जगन्मिथ्या जीवो ब्रह्मैव नापरः। बहु उत्तमः अत्र सिद्धान्तः दर्शितः। केचन जनाः केचन महापुरुषाः तत्त्वचिन्तकाः तथा कथयन्ति। अत्र वदतो व्याघातः अस्ति। कश्चिदेकः दोषः वर्तते तस्मिन् श्लोके, तथा नास्ति। तत्र अस्माकं गतिः नास्ति इति कृत्वा वयं न जानीमः। नान्यथा अयं सिद्धान्तः बहु गर्भिततया भगवत्पादैः प्रदत्तः वर्तते। ब्रह्म सत्यमुक्तं जगत् मिथ्या इति कथितं। जगत् इति ब्रह्मणः एव कार्यमस्ति, तर्हि मिथ्या कथं भवितुमर्हति? तथापि सम्पूर्णं जगत् तस्मिन् ब्रह्मणि विलीनं भवति। ब्रह्म तत्त्वं विलीनं न भवति, किन्तु ब्रह्मणा यत् जगत् निर्मितं तत् जगत् विलीनं भवति इति कृत्वा मिथ्या इति उक्तम्। ब्रह्मतत्त्वं शाश्वततत्त्वम् अस्ति, तस्य विलीनीकरणं न भवति, जगतः विलीनीकरणं भवति इति कृत्वा तत्र उक्तं वर्तते। एतस्य जीवस्य एकः कालः अस्ति, एका मर्यादा अस्ति, एका सीमा अस्ति इति कृत्वा तावत्कालपर्यन्तमेव इदं शरीरं वर्तते, अयं जीवः अस्ति। पश्चात् एतस्य जीवस्य परिणतिः पुनः तस्मिन् ब्रह्मणि एव भवति। अयं दार्शनिकः सिद्धान्तः भगवत्पादैः दर्शितः वर्तते। यदा अन्तिमकालः आसीत् भगवत्पादानां, तस्मिन् समये तेषां शिष्याः अवोचन्, एवं च ते पृष्टवन्तः यत् अस्माभिः भवद्भिः बहवः ग्रन्थाः प्रदत्ताः, किन्तु तेषां सर्वेषां ग्रन्थानां सारभूततत्त्वेन यदि अस्माभिः किमपि वक्तव्यं भवति, यथा भगवान् वेदव्यासः कथयति, 18 पुराणेषु व्यासस्य वचनद्वयं परोपकारः पुण्याय पापाय परपीडनम् इति 18 पुराणानां सारः। तद्वत् भगवत्पादैः श्रीमत् शङ्कराचार्यैः यावन्तः ग्रन्थाः रचिताः सन्ति, तेषां सर्वेषामपि ग्रन्थानां सारः भगवत्पादाः कथयन्ति मया रचिताः ग्रन्थाः तेषां ग्रन्थानामेव सारः इति न। अस्माकं भारतीयपरम्परायां यावन्ति शास्त्राणि सन्ति, यावन्तः ग्रन्थाः सन्ति, तेषां सर्वेषामपि ग्रन्थानां यदि अर्कः प्राप्तव्यः अस्ति चेत् अयमेव अर्कः वर्तते, अयमेव सारः अस्ति। सारं सारं समुद्धृतम् इति अत्र वक्तुं शक्यते यत् ब्रह्म सत्यं जगत् मिथ्या जीवो ब्रह्मैव नापरः। अयं सिद्धान्तः तैः अन्तिम अवस्थायां प्रदत्तः वर्तते, न विस्मर्तव्यम् इति अस्माभिः। अतः यावत् कालपर्यन्तं वयं सत्यस्वरूपं न जानीमः तावत् कालपर्यन्तं भ्रान्तिः अस्ति। निद्रायां कश्चित् जल्पति तद्वद् अयं जनः जाग्रतावस्थायामपि जल्पति। यद् ब्रह्मतत्त्वं विहाय अन्यत् किमपि तत्त्वमस्ति इति विचारयति वदति चेत् इदमेकमेव तत्त्वं वर्तते। इदं जगत् ब्रह्मणः कार्यम् अस्ति, सत् तस्य कारणम् अस्ति। तर्हि सत् कारणं जगत् कार्यम्। अद्य अस्माभिः एतयोः द्वयोः विषययोः विचारः कर्तव्यः। अत्र एतयोः द्वयोः विषययोः इति सप्तमी द्विवचनं स्वीकर्तव्यं, न तु षष्ठी द्विवचनम्। अत्र अस्माभिः विचारः कर्तव्यः अस्ति। अद्य अस्माकं चिन्तनस्य विषयः कः? तर्हि अद्य अस्माकं चिन्तनस्य विषयः अस्ति जगत् कार्यं सत् कारणम्। सत्यं यदस्ति, यत् सत्यमस्ति, सत्यसङ्कल्पः ईश्वरः परमात्मा अस्ति, तत् सत् नाम सत्यं, तत् सत्यम् एव कारणमस्ति, जगत् कार्यमस्ति। चिन्तनस्य अयं बिन्दुः वर्तते। यदि कश्चित् जनः आग्रहपूर्वकं कथयति यत् ब्रह्मतत्त्वं विहाय अपि अन्यत् किमपि तत्त्वम् अस्ति, कदाचित् कश्चित् वदति, अस्माभिः विचारः क्रियते, कल्पना क्रियते, यत् कश्चित् वदति विवेकचूडामणिं न जानाति, दार्शनिकसिद्धान्तान् न जानाति इति कृत्वा सः कथयति कदाचित् ब्रह्मतत्त्वं विहाय अन्यदपि तत्त्वम् अस्ति। तर्हि तत्र तस्य दोषः नास्ति। सः कथयति अन्यत् तत्त्वम् अस्ति, तेन अन्यत् तत्त्वं भविष्यति इति न। यथा कश्चित् निद्रायां जल्पति तद्वदयमपि जल्पति इति अस्माभिः अनेन श्लोकेन सिद्धं कर्तव्यं भवति। अतः द्वैत भावः अस्ति तावत् कालपर्यन्तं भेददृष्टिः अस्ति। यावत् कालपर्यन्तं द्वैत भावः अस्ति
तावत् कालपर्यन्तं भेददृष्टिः अस्ति। विचारयन्तु, भवतु मध्वाचार्यस्य अयं सिद्धान्तः वर्तते, तथापि जागृतावस्थायाम् अस्माभिः एतत् स्वीकर्तव्यं भवति। तावत् कालपर्यन्तं भेददृष्टिः अस्ति, यावत् कालपर्यन्तं द्वैतभावः अस्ति। अर्थात् द्वैतभावः नाम किम्? अहं जीवात्मा, सः परमात्मा इति भेदः कृतः चेत् तत्र किन्तु तस्यैव अहम् अंशः इति अभेददृष्टिः अस्ति, अयम् अद्वैतभावः अस्ति इति कृत्वा भगवत्पादैः उक्तं यत् जीवो ब्रह्मैव नापरः न अपरः। अयं जीवः ब्रह्म एव अस्ति, अपरं किमपि नास्ति इति अत्र प्रोक्तं वर्तते। तर्हि अनेन सिद्धान्तेन भवतु अयं श्लोकः, अयं सिद्धान्तः अत्र पूर्णतां न गच्छति, किन्तु कालक्रमेण पुनः एतस्मिन् विषये काचित् चर्चा भविष्यति। कालः सञ्जातः इति अनुसन्धानपूर्वकं द्वाभ्यां श्लोकाभ्यां सत्रमिदम् अस्माभिः भगवच्चरणयोः समर्प्यते। एवं च धन्यवादपुरस्सरम् इदं सत्रं पूर्णं क्रियते। धर्मस्य विजयो भूयाद् धर्मस्य पराभवः, प्राणिनां चैव सद्भावः भूयाद् विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति। ओम।